ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः। तत्र राजभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतविताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः। तत्र राजभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतविताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः। तत्र राजभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतविताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः। तत्र राजभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतविताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः
रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः तत्रिराजभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतवीताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः तत्रिराजभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतवीताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः तत्रिराजभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतवीताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः तत्रिराजभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतवीताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः तत्रिराजभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतवीताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य
न च सर्पेण दश्यते। अग्निचोरभयं नास्ति। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठ ठ ठ स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः। तत्र राजभयं नास्ति। यान्ति कर्णे जपातक्षं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। न काले मरणं तस्य न च सर्पेण दश्यते। अग्निचोरभयं नास्ति। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठ ठ ठ स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः। तत्र राजभयं नास्ति। यान्ति कर्णे जपातक्षं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। न काले मरणं तस्य न च सर्पेण दश्यते। अग्निचोरभयं नास्ति। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठ ठ ठ स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः। तत्र राजभयं नास्ति। यान्ति कर्णे जपातक्षं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। न काले मरणं तस्य न च सर्पेण दश्यते। अग्निचोरभयं नास्ति। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठ ठ ठ स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः। तत्र राजभयं नास्ति। यान्ति कर्णे जपातक्षं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। न काले मरणं तस्य न च सर्पेण दश्यते। अग्निचोरभयं नास्ति। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठ ठ ठ स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः।
विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः तत्र राज्यभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतविताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः तत्र राज्यभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतविताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः तत्र राज्यभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतविताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः तत्र राज्यभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतविताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः तत्र राज्यभयं नास्ति
यान्ति कर्णे जपातक्षं शाकिनी भूतवीताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः तत्र राजभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतवीताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः तत्र राजभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतवीताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसि देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः तत्र राजभयं नास्ति यान्ति कर्णे जपातक्षं शाकिनी भूतवीताला राक्षसाः प्रभवन्ति नो न काले मरणं तस्य न च सर्पेण दश्यते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठ ठ ठ स्वाहा।